ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मगिलिचर्लवेणुगोपाल दत्तात्रेय स्वामिने नमः। ओम शां मं जां महीं ओम ह्रां धूं त्रं ज्ञं ओम नमः शिवाय। वेणुदत्तात्रेय नमः। ओम ऐं द्रौं भ्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः। ओम ह्रीं ह्रौं ह्रीं ह्रौं विष्णुशक्तये नमः। ओम नमो नारायणाय। ओम नृसिंहाय नमः। ओम श्रीलक्ष्मी नृसिंहाय नमः। श्री नृसिंहाय नमः। श्री नृसिंहस्तुति सिनिश्चिरकृतम्। श्रीकृष्ण उवाच सुलभो भक्तियुक्तानां दुर्दर्शो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः शनैश्चरस्तत्र नृसिंहदेवा स्तुतिं चकारामलचित्तवृत्तिः प्रणम्य साष्टाङ्गमशेषलोक किरीटनीराजितपादपद्मौ श्रीशनिर्वाच यत्पादपङ्कजरजः परमादरेण संसेवितं सकलकल्मषराशिनाशं कल्याणकारकमशेषनिजानुगानां सत्वं नृसिंहमयि देहि कृपावलोकम्। सर्वत्र चञ्चलतया स्थितया हि लक्ष्म्या ब्रह्मादिवन्द्यपदया स्थिरयान्यसेवी पादारविन्दयुगलं परमादरेण सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमागमशिरप्रतिपाद्यमाद्यो आध्यात्मिकादिपरितापहरं विचिन्त्य योगीश्वरैरपगताखिलदोषसङ्गैः सत्वं नृसिंहमयि देहि कृपावलोकम्। प्रह्लादभक्तवचसा हरिराविरासी स्तम्भे हिरण्यकशिपो यमुदारभावः ऊर्वो निधाय उदरं नगरैर्ददार सत्वं नृसिंहमयि देहि कृपावलोकम्। यो नैजभक्तमनलाम्बुलिभूधरोग्र शृङ्गप्रपातविशदन्तसरीसृपेभ्यः सर्वात्मकः परमकारुणिको ररक्ष सत्वं नृसिंहमयि देहि कृपावलोकम्। यन्निर्विकारपररूपविचिन्तनेन योगीश्वरा विषयवीतसमस्तरागाः विश्रान्तिमापुरविनाशवतीं पराख्यां सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमुग्रमरिमर्दना भावशाली सञ्चिन्तनेन सकला भवभीतिहारी भूतद्व्यरग्रहसमुद्भवभीतिनाशं सत्वं नृसिंहमयि देहि कृपावलोकम्। यस्योत्तमं यश उमापतिमग्रजन्म शक्रादिदैवतसु सभासु समस्तगीतम् उत्पैकसर्वशमलप्रशमेकदक्षं सत्वं नृसिंहमयि देहि कृपावलोकम्। श्रीकृष्ण उवाच इत्थं श्रुत्वा स्तुतिं देवः शनिना कल्पितां हरिः उवाच ब्रह्मवृन्दस्थं शनिं तं भक्तवत्सलः। श्रीनृसिंह उवाच प्रसन्नोऽहं शने तुभ्यं वरं वरय शोभनं यं वाञ्छसि तमेव त्वं सर्वलोकहितावहम्। ऋषिर्वाच नृसिंहत्वं मयि कृपां कुरु देवदयानिधे मद्वासरस्तव प्रीतिकरः स्याद्देवतापते मत्कृतं
त्वत्परं स्तोत्रं शृण्वन्ति च पठन्ति च सर्वान् कामान् पूरयेधाः तेषां त्वं लोकभावना। श्रीनृसिंह उवाच तदैवास्तु देहं वै रक्षो भुवनसंस्थितः भक्तकामान् पूरयिष्ये त्वं ममैकं वचः शृणु। तत्कृतं मत्परं स्तोत्रं यः पठेत् शृणुयाच्छयः द्वादशाष्टमजन्मस्थात् तद्भयं मास्तु तस्य वै। नरहरिं देवं तथेति प्रत्युवाचः ततः परमसन्तुष्टो जयेति मुनयो वदन्। श्रीकृष्ण उवाच इदं शनैश्चरस्याध नृसिंहदेव संवादमेतत्स्तवनं च मानवः शृणोति यश्रावयते च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम् इति श्रीभविष्योत्तरपुराणे श्रीशनैश्चरकृत श्रीनृसिंहस्तुतिः सम्पूर्णम्। ॐ श्रीनृसिंहाय नमः। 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 अथ श्रीलक्ष्मीनृसिंहसहस्रनामस्तोत्रम् अद्य करिष्ये नमः। पूर्वपीठिका। मार्कण्डेय उवाच एवं युद्धमभूद्घोरं रौद्रं दैत्यबलैः सह नृसिंहस्याङ्गसम्भूतैर्नारसिंहैरनेकशः दैत्यकोटिर्हतास्तत्र केचिद्भीताः पलायिताः तं दृष्ट्वातीव संक्रुद्धो हिरण्यकशिपुः स्वयम् भूतपूर्वैरमृत्युर्मे इति ब्रह्मवरोद्धतः ववर्षशरवर्षेण नारसिंहो भृशं बली द्वन्द्वयुद्धमभूदुग्रं दिव्यवर्षसहस्रकं दैत्येन्द्रे साहसं दृष्ट्वा देवाश्चेन्द्रपुरोगमाः श्रेयः कस्य भवेदत्र इति चिन्ता पराभवन् तदा क्रुद्धो नृसिंहस्तो दैत्येन्द्रप्रहितान्यपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं रौद्रं पाशुपतं ब्राह्मं कौबेरं कुलिशासनम् आग्नेयं वारुणं सौम्यं मोहनं सौरपार्वतं भार्गवादि बहून्यस्त्राण्यभक्षयत बहून्यस्त्राण्यवक्षयत कोपनः सन्ध्याकाले सभाद्वारे स्वाङ्गे निक्षिप्य भैरवः ततः खड्गधरं दैत्यं जग्राह नरकेसरी हिरण्यकशिपोर्वक्षो विदार्यातीव रोषितः रौद्रस्य चान्द्रमालानि
नखैर्वज्रसमप्रभैः मेने कृतार्थमात्मानं सर्वतः पर्यवैक्षता हर्षिता देवता सर्वा पुष्पवृष्टिमवाकिरन् देवदुन्दुभयोने दुर्विमलाश्च दिशो भवन् नरसिंहमदेवोग्रं विकीर्णवदनं वृषं लेलिहानं च गर्जन्तं कालानलसमप्रभम् अतिरौद्रं महाकायं महादंश्रं महारुतं महासिंहं महारूपं दृष्ट्वा संक्षुभितं जगत् अर्वदेव गणैः सार्धं तत्रागत्य पितामहः आगन्तुकैर्भूतपूर्वैः वर्तमानैरनुत्तमैः गुणैर्नामसहस्रेण तुष्णातुस्तावश्रुतिसम्मतैः ॐ नमः श्रीमद्दिव्यलक्ष्मी नृसिंह सहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः श्रीलक्ष्मी नृसिंहो देवता अनुष्टुप्छन्दः श्रीनृसिंहः परमात्मा बीजं लक्ष्मीर्मायाशक्तिः जीवो बीजं बुद्धिः शक्तिः उदानवायुः बीजं सरस्वती शक्तिः व्यञ्जनानि बीजानि सर्वाशक्त्ययः ॐ सौं ह्रीं इति बीजानि ॐ श्रीं औं इति शक्तयः विकीर्ण नकदंष्ट्रायुधायेति कीलकम् अकारादिति बोधकं श्रीलक्ष्मी नृसिंह प्रसादशिष्यग्ने श्रीलक्ष्मी नृसिंह सहस्रनामस्तोत्र मन्त्रजपे विनियोगः न्यासः ओं लक्ष्मी नृसिंहाय नमः अंगुष्ठाभ्यां नमः ओं वज्रनखाय नमः तर्जनीभ्यां नमः ओं महारुद्राय नमः मध्यमाभ्यां नमः ओं सर्वतोमुखाय नमः अनामिकाभ्यां नमः ओं विकटास्याय नमः कनिष्ठिकाभ्यां नमः ओं वीराय नमः करतलकरपृष्ठाभ्यां नमः एवं हृदयादिन्यासः दिग्बन्धः ॐ ऐन्द्रीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ आग्नेयीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ यां दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ नैऋति दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ वारुणीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ वायवीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ कौबेरीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ ईशानीं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ ऊर्ध्वां दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ अधस्ताद्दिशं दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा ॐ अन्तरिक्षां दिशं सुदर्शनेन बध्नामि नमश्चक्राय स्वाहा अदध्यानं सत्यज्ञानसुखस्वरूपममलं क्षीराब्धिमध्ये स्थितं योगारूढमतिप्रसन्नवदनं भूषासहस्रोज्ज्वलं कियक्षं चक्रपिनाकसाभयकरान् बिभ्राणमर्कच्छविं क्षत्रीभूतपणीन्द्रबिन्दुदपबिन्दुधवलं लक्ष्मीनृसिंहं भजे उमा उपास्महे नृसिंहाख्यं ब्रह्मवेदान्तगोचरं भूयो संसारच्छेदहेतुं जगद्गुरुम् अधस्तोत्रं ब्रह्मोवाच ॐ ह्रीं श्रीं ऐं क्षौं ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे वज्रदेहाय वज्राय नमो वज्रनखाय च वासुदेवाय वन्द्याय वरदाय वरात्मने वरदाभयहस्ताय वराय वररूपिणे
वरेण्याय वरिष्ठाय श्रीवराय नमो नमः। प्रह्लादवरदायैव प्रत्यक्षवरदाय च परात्परपरेशाय पवित्राय पिनाकिने पावनाय प्रसन्नाय पासिने पापहारिणे पुरुष्टुताय पुण्याय पुरुहूताय ते नमः। सत्पुरुषाय तद्ध्याय पुराणपुरुषाय च पुरोधसे पूर्वजाय पुष्कराक्षाय ते नमः। पुष्पहासाय हासाय महाहासाय चाङ्गिने सिंहाय सिंहराजाय जगद्वश्याय ते नमः। अट्टहासाय रोषाय जलवासाय ते नमः। भूतावासाय भूताभासाय श्रीनिवासाय खड्गिने खड्गजिह्वाय सिंहाय खड्गवासाय ते नमः। नमो मूलाधिवासाय धर्मवासाय दन्भिने धनञ्जयाय धन्याय नमो मृत्युञ्जयाय च शुभञ्जयाय सूत्राय नमः शत्रुञ्जयाय च निरञ्जनाय नीराय निर्गुणाय गुणाय च निष्प्रपञ्चाय निर्वाणप्रदाय निबिडाय च निरालम्बाय नीलाय निष्कलाय कलाय च निमेषाय निबन्धाय निमेषगमनाय च निर्द्वन्द्वाय निराशाय निश्चयाय निराय च निर्मलाय निबन्धाय निर्मोहाय निराकृते नमो नित्याय सत्याय सत्कर्मनिरताय च अच्छध्वजाय मुञ्जाय मुञ्जकेशाय केशिने हरीशाय च शेषाय गुणाकेशाय वै नमः। सुकेशायोर्ध्वकेशाय केशसंहारकाय च जलेशाय स्थलेशाय पद्मेशायोग्ररूपिणे उशेषयाय कूलाय केशवाय नमो नमः। सूक्तिकर्णाय सूक्ताय रक्तजिह्वाय रागिने दीप्तरूपाय दीप्ताय प्रदीप्ताय प्रलोभिने प्रच्छिन्नाय प्रबोधाय प्रभवे विभवे नमः। प्रभञ्जनाय पान्थाय प्रमाय प्रमिताय च प्रकाशाय प्रतापाय प्रज्वलोज्ज्वलाय च ज्वालामाला स्वरूपाय ज्वलजिह्वाय उज्ज्वालिने महोज्ज्वलाय कालाय कालमूर्तिधराय च कालान्तकाय कल्पाय कलनाय कृते नमः। कालचक्राय चक्राय वषट्चक्राय चक्रिणे अक्रूराय कृतान्ताय विक्रमाय क्रमाय च कृतिने कृत्तिवासाय कृतघ्नाय कृतात्मने संक्रमाय च क्रुद्धाय क्रान्तलोकत्रयाय च अरूपाय स्वरूपाय हरये परमात्मने अजयायादिदेवाय अक्षयाय अक्षयाय च अघोराय सुघोराय घोरघोरतराय च नमो स्वघोरवीर्याय लसद्घोराय ते नमः। घोराध्यक्षाय दक्षाय दाक्षिणार्याय शम्भवे अमोघाय गुणौघाय अनघाय कानगायाघाताहारिणे मेघनादाय नादाय तुभ्यं मेघात्मने नमः। मेघवाहनरूपाय मेघश्यामाय मालिने व्यालयज्ञोपवीताय व्याघ्रदेहाय वै नमः। व्याघ्रपादाय च व्याघ्रकर्मिणे व्यापकाय च विकटास्याय वीराय विस्तरश्रवसे नमः। विकीर्णनकदंष्ट्राय नकदंष्ट्रायुधाय च विश्वसेनाय सेनाय विह्वलाय बलाय च विरूपाक्षाय वीराय विशेषाक्षाय साक्षिणे वीतशोकाय विस्तीर्णवदनाय नमो नमः। विधानाय विधेयाय विजयाय जयाय च विभुदाय विभावाय नमो विश्वम्भराय च वीतरागाय विप्राय विटङ्कनयनाय च विपुलाय विनीताय विश्वयोने नमो नमः। विडम्बनाय वित्ताय विश्रुताय वियोनये चिदम्बराय विह्वलाय विवादाय नमो व्याहृतये नमः। विलासाय विकल्पाय महाकल्पाय ते नमः। बहुकल्पाय कल्पाय कल्पातीताय शिल्पिने कल्पनाय स्वरूपाय मणिदल्पाय वै नमः।
सचित्प्रभाय ताक्षाय तरुणाय तरस्विने तपनाय तरक्षाय तापत्रयहराय च तारकाय तमोघ्नाय तत्त्वाय च तपस्विने तक्षकाय तनुत्राय सठिने तरलाय च शतरूपाय शान्ताय शतधाराय ते नमः शतभद्राय ताक्षाय स्थितये शतमूर्तये शतक्रतुस्वरूपाय शाश्वताय शतात्मने नमः सहस्रशिरसे सहस्रवदनाय च सहस्राक्षाय देवाय दिशस्रोत्राय ते नमः नमः सहस्रजिह्वाय महाजिह्वाय ते नमः सहस्रनामधेयाय सहस्राक्षिधराय च सहस्रभावे तुभ्यं सहस्रबाहवे तुभ्यं सहस्रचरणाय च सहस्रार्कप्रकाशाय सहस्रायुधधारिणे नमस्तूलाय सूक्ष्माय सुसूक्ष्माय नमो नमः सुक्षुण्णाय सुभिक्षाय सुराध्यक्षाय शौरिणे धर्माध्यक्षाय धर्माय लोकाध्यक्षाय वै नमः प्रजाध्यक्षाय शिक्षाय विपक्षक्षयमूर्तये कालाध्यक्षाय तीक्ष्णाय मूलाध्यक्षाय ते नमः अदोक्षजाय मित्राय सुमित्रवरुणाय च शत्रुघ्नाय विघ्नाय विघ्नकोटिहराय च रक्षोघ्नाय तमोघ्नाय भूतघ्नाय नमो नमः भूतपालाय भूताय भूतावासाय भूतिने भूतवेतालघाताय भूताधिपतये नमः भूतग्रहविनाशाय भूतसंयमते नमः महाभूताय भृगवे सर्वभूतात्मने नमः सर्वारिष्टविनाशाय सर्वसम्पत्कराय च सर्वाधाराय सर्वाय सर्वार्तिहरये नमः सर्वदुःखप्रशान्ताय सर्वसौभाग्यदायिने सर्वज्ञायाप्यनन्ताय सर्वशक्तिधराय च सर्वैश्वर्यप्रदात्रे च सर्वकार्यविधायिने सर्वज्वरविनाशाय सर्वरोगापहारिणे सर्वाविचारहन्त्रे च सर्वैश्वर्यप्रदायिने लिङ्गाक्षायैकशृङ्गाय विशृङ्गाय मरीचये बहुशृङ्गाय लिङ्गाय महाशृङ्गाय ते नमः माङ्गल्याय मनोज्ञाय मन्तव्याय महात्मने महादेवाय देवाय मातुलिङ्गधराय च महामाया प्रसूताय प्रस्तुताय च मायिने अनन्तानन्तरूपाय मायिने जलशायिने महोदराय मन्दाय मददाय मदाय च मधुकैटवहन्ते च माधवाय मुरारये महावीर्याय धैर्याय चित्रवीर्याय ते नमः चित्रकूर्माय चित्राय नमस्ते चित्रभानवे मायातीताय मायाय महावीराय ते नमः महातेजाय बीजाय तेजोधाम्ने च बीजिने तेजोमय नृसिंहाय नमस्ते चित्रभानवे महादंश्राय तुष्टाय नमः पुष्टिकराय च विपिविष्टाय हृष्टाय पुष्टाय परमेष्ठिने विशिष्टाय च शिष्टाय गरिष्ठाय इष्टदायिने नमो ज्येष्ठाय श्रेष्ठाय तुष्टायामिततेजसे अष्टांगन्यस्तरूपाय सर्वदुष्टान्तकाय च वैकुण्ठाय विकुण्ठाय केशिकण्ठाय ते नमः कण्ठीरवाय लुण्ठाय निष्ठठाय हताय च सत्पोद्रिक्ताय रुद्राय रुद्रदुस्सामगाय च ऋतुध्वजाय वज्राय मन्त्रराजाय मन्त्रिणे त्रिनेत्राय त्रिवर्गाय त्रिधाम्ने च त्रिशूलिने त्रिकालज्ञानरूपाय त्रिदेहाय त्रिधात्मने नमः त्रिमूर्तिविद्याय त्रितत्त्वज्ञानिने नमः अक्षोभ्यानिरुद्धाय अप्रमेयाय भानवे अमृताय अनन्ताय अमिताय अमितौजसे अपमृत्यु विनाशाय अपस्मार विघातिने अन्नदाय अन्नरूपाय अन्नाय अन्नभुजे नमः नाट्याय निरवज्याय विद्याय अद्भुतकर्मणे सद्योजाताय संघाय वैद्युताय नमो नमः अद्वातीताय
सत्वाय वागतीताय वाग्गिरे वागीश्वराय गोपाय गोहिताय गवांपते गंधर्वाय गभीराय गर्जितायोजिताय च पर्जन्याय प्रबुद्धाय प्रधानपुरुषाय च पद्माभाय सुनाभाय पद्मनाभाय मानिने पद्मनेत्राय पद्मायाः पतये नमः पद्मोदराय भूताय कल्पोद्भवाय च नमो हृत्पद्मवासाय भूपद्मोद्धरणाय च शब्द ब्रह्मस्वरूपाय ब्रह्मरूपधराय च ब्रह्मणे ब्रह्मरूपाय पद्मनेत्राय ते नमः ब्रह्मदाय ब्रह्मणाय ब्रह्मात्मने नमः सुब्रह्मण्याय देवाय ब्रह्मण्याय त्रिवेदिने परब्रह्मस्वरूपाय पंचब्रह्मात्मने नमः नमस्ते ब्रह्मशिरसे सदा अश्वशिरसे नमः अथर्वशिरसे नित्यम अशनि प्रमिताय च नित्यम अशनि प्रमिताय च नमस्ते तीक्ष्णदंष्ट्राय लोलाय ललिताय च लावण्याय लवित्राय नमस्ते भासकाय च लक्षणज्ञाय लक्षणाय नमो नमः लसद्दीप्ताय लिप्ताय विष्णवे प्रभ विष्णवे कृष्णिमूलाय कृष्णाय श्री महाविष्णवे नमः हस्यामि त्वां महासिंहं हारिणं वनमालिनं किरीटिनं कुण्डलिनं सर्वाङ्गं सर्वतोमुखं सर्वतः पाणिपादोर सर्वतोष्टिशिरोमुखं सर्वेश्वरं सदा तुष्टं समर्थं समरप्रियं बहुयोजन विस्तीर्णं बहुयोजनमायतं बहुयोजनकष्टाङ्गिं बहुयोजननासिकं महारूपं महावक्त्रं महादंष्ट्रं महाभुजं महानादं महारौद्रं महाकायं महाबलम् अनानाभे ब्रह्मणो रूपा आमं रूपम् आगलाद्वैष्णवं तदा रुद्रमीशानं तदग्रे सर्वतः शिवं नमोस्तु नारायण नारसिंह नमोस्तु नारायण वीरसिंह नमोस्तु नारायण क्रूरसिंह नमोस्तु नारायण दिव्यसिंह नमोस्तु नारायण व्याघ्रसिंह नमोस्तु नारायण पुत्यसिंह नमोस्तु नारायण पूर्णसिंह नमोस्तु नारायण रौद्रसिंह नमो नमो भीषणभद्रसिंह नमो नमो विक्पलनेत्रसिंह नमो नमो ब्रह्मितभूतसिंह नमो नमो निर्मलचित्रसिंह नमो नमो निर्जितकालसिंह नमो नमः कल्पितकल्पसिंह नमो नमो कामदकामसिंह नमो नमस्ते भुवनैकसिंह द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्टाद्भुतं रूपमुग्रं तदेववेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहित्वा सुरदङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति हस्तीत्युक्त्वा मुनयः सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च वासाद्या विश्वदेवा मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ति त्वां विस्मिताश्चैव सर्वे लेलिह्यसेऽग्रसमानसमन्ता लोकान् समग्रान् वदनैर्गलद्भिः तेजोभिरपूर्व ओर्यजगत्प्रसमग्रं वासस्तवोग्रा प्रतपन्ति विष्णो भविष्णुस्त्वं सहिष्णुस्त्वं जिष्णुरेव च पृथिवीमन्तरिक्षं त्वं पर्वतारण्यमेव च कलिकाष्ठाविलिप्तस्त्वं मुहूर्तप्रहरादिकम् अहोरात्रं त्रिसन्ध्या च मासत्वत्सर मास ऋतुवत्सर युगादिर्युगभेदस्त्वं संयुगो युगसन्धयः नित्यं नैमित्तिकं दैनं महाप्रलयमेव च करणं कारणं कर्ता भर्ता हर्ता त्वमीश्वरः सत्कर्ता सत्कृचित् गोप्ता सच्चिदानन्दविग्रह
प्राणत्वं प्राणिनां प्रत्यगात्मा त्वं सर्वदेहिनां सुज्योतिस्त्वं परञ्ज्योतिरात्मज्योतिः सनातनः ज्योतिर्लोकस्वरूपस्त्वं ज्ञो ज्योतिर्ज्योतिषां पतिः ज्योतिर्ज्योतिषां पतिः स्वाहाकार स्वधाकारो वषट्कार कृपाकरः अंतकारो निराकारो वेगाकारश्च शंकरः अकारादि हकारांत ओंकारो लोककारकः एकात्मा त्वमनेकात्मा आत्मात्मा च चतुरात्मा चतुर्भुजः चतुरोर्ते चतुर्मूर्ति चतुर्द्रंष्ट्रा चतुर्वेदमयोत्तमः लोकप्रिय लोकगो लोकगुरु लोकेशो लोकनायकः लोकसाक्षी लोकपतिर्लोकात्मा लोकलोचनः लोकाधारो बृहल्लोको लोकालोकमयो विभुः लोककर्ता विश्वकर्ता कृतावर्त कृतागमः अनादिस्त्वमनन्तस्त्वम् अभूतो त्वम् अभूतो भूतविग्रहः स्तुतिस्तुत्यस्तव प्रीतः स्तोतानेता नियामकः त्वं गतिस्त्वं मतिर्मह्यं पिता माता गुरुस्सखा सुहृदश्चात्मरूपस्त्वं त्वां विना नास्ति मे गतिः नमस्ते मंत्ररूपाय अस्त्ररूपाय ते नमः बहुरूपाय रूपाय पंचरूपाय धराय च भद्ररूपाय रूढ़ाय योगरूपाय योगिने समरूपाय योगाय योगपीठे पीठस्थिताय च योगगम्याय सौम्याय ध्यानगम्याय ध्यायिने ज्ञेयगम्याय धाम्ने च धामाधिपतये नमः धराधराय धर्माय धारणाभिरताय च नमो दात्रे च संधात्रे विधात्रे च धराय च दामोदराय दान्ताय दानवान्तकराय च नमः संसारवैज्ञाय भेषजाय नमो नमः क्षीरध्वजाय सीताय वाताय प्रमिताय च सारस्वताय संसारनाशाय क्षमायिने आशीचर्मधरायैव षट्कर्मनिरताय च विकर्माय सुकर्माय परकर्म विधायिने सुशर्मे मन्मथाय नमो वर्माय वर्मिणे खरिचर्मवसानाय करालवदनाय च कवये पद्मगर्भाय भूतगर्भगृणानिधे ब्रह्मगर्भाय गर्भाय बृहद्गर्भाय दुर्जटे नमस्ते विश्वगर्भाय श्रीगर्भाय जितारये नमो हिरण्यगर्भाय हिरण्यकवचाय च हिरण्यवर्णदेहाय हिरण्याक्षविनाशिने हिरण्यकशिपोषन्त्रे हिरण्यनयनाय च हिरण्यरेतसेतुभ्यं हिरण्यवदनाय च नमो हिरण्यशृङ्गाय निशृङ्गाय च शृङ्गिणे भैरवाय सुकेशाय भीषणाय अन्त्रमालिने चण्डाय रुण्डमालाय नमो दण्डधराय च अखण्डतत्त्वरूपाय कमण्डलुधराय च नमस्ते कण्डसिंहाय सत्यसिंहाय ते नमः नमस्ते श्वेतसिंहाय पीतसिंहाय ते नमः नीलसिंहाय नीलाय रक्तसिंहाय ते नमः नमो हारिद्रसिंहाय धूम्रसिंहाय ते नमः मूलसिंहाय मूलाय मृगसिंहाय ते नमः पातालस्थितसिंहाय नमः पर्वतवासिने नमो जलस्थसिंहाय अन्तरिक्षस्थिताय च कालाग्निरुद्रसिंहाय चण्डसिंहाय ते नमः अनन्तसिंहसिंहाय अनन्तगतये नमः नमो विचित्रसिंहाय बहुसिंहस्वरूपिणे अभयङ्करसिंहाय नरसिंहाय ते नमः नमोऽस्तु सिंहराजाय नारसिंहाय ते नमः सप्ताब्दिमेकलायैव सत्यस्वरूपिणे सप्तलोकान्तरस्थाय सप्तस्वरमयाय च सप्ताच्चैरूपदंष्ट्राय सप्ताक्षरधरूपिणे सप्तवायुस्वरूपाय सप्तछन्दोमयाय च स्वच्छाय स्वच्छरूपाय स्वच्छन्दाय च ते नमः श्रीवत्साय सुवेशाय श्रुतये श्रुतिमूर्तये शुचिश्रवाय शूराय सुप्रभाय सुधन्विने शुभ्राय सुरनाथाय सुप्रभाय शुभाय च
सुदर्शनाय सूक्ष्माय निरुक्ताय नमो नमः उप्रभाय स्वभावाय भवाय विभवाय च सुशाकाय विशाखाय सुमुखाय मुखाय च सुनखाय सुदंश्राय सुरधाय सुधाय च शांत्याय सुरमुख्याय प्रख्याताय प्रभाय च नमः कट्वांगहस्ताय खेटमुद्गरपाणये खगेन्द्राय मृगेन्द्राय नागेन्द्राय दृढाय च नागकेयूरहाराय नागेन्द्राय घमद्दिने नदीवासाय नग्नाय नानारूपधराय च नागेश्वराय नागाय नमिताय नराय च नागान्तकरधायैव नरनारायणाय च नमो मत्स्यस्वरूपाय कच्छपाय नमो नमः नमो यज्ञवराहाय नरसिंहाय ते नमः विक्रमाक्रांतलोकाय वामनाय महोजसे नमो भार्गवरामाय रावणान्तकराय च नमस्ते बलरामाय कंसप्रध्वंसकारिणे बुद्धाय बुद्धरूपाय तीक्ष्णरूपाय कल्किने आत्रेयाग्निनेत्राय कपिलाय द्विजाय च क्षेत्राय पशुपालाय पशुवक्त्राय ते नमः गृहस्थाय वनस्थाय यतये ब्रह्मचारिणे वर्गापवर्गदात्रे च तद्भोक्त्रे च मुमुक्षवे आलग्रामनिवासाय क्षीराब्धिसेनाय च श्रीशैलाद्रिनिवासाय शीलावासाय ते नमः योगिवृत्पद्मवासाय महाहासाय ते नमः गुहावासाय गुह्याय गुप्ताय गुरवे नमः नमो मूलादिवासाय नीलवस्त्रधराय च पीतवस्त्राय शस्त्राय रक्तवस्त्रधराय च रक्तमाला विभूषाय रक्तगन्धानुलेपिने दुरन्धराय दूताय दुर्धराय धराय च दुर्मदाय दुरन्ताय दुर्धराय नमो नमः दुर्निरीक्षाय निष्ठाय दुर्दर्शाय द्रुमाय च दुर्भेदाय दुराशाय दुर्लभाय नमो नमः दृप्ताय तृप्ताय दृप्तवक्त्राय अदृप्तनयनाय च दृप्ताय दृप्तवक्त्राय अदृप्तनयनाय च उन्मत्ताय प्रमुक्ताय नमो दैत्यारये नमः रसज्ञाय रसेशाय आरक्तरसनाय च पथ्याय परितोषाय रथ्याय रसिकाय च ऊर्ध्वकेशोर्ध्वरूपाय नमस्ते तोर्ध्वरेतसे ऊर्ध्वसिंहाय सिंहाय नमस्ते तोर्ध्वबाहवे परप्रध्वंसकायैव शङ्खचक्रधराय च गदापद्मधरायैव पञ्चबाणधराय च अमेश्वराय कामाय कामपालाय कामिने नमः कामविहाराय कामरूपधराय च सोमसूर्याग्निनेत्राय सोमपाय नमो नमः नमः सोमाय वामाय वामदेवाय ते नमः सामस्वनाय सौम्याय भक्तिगम्याय वै नमः कूष्माण्डगणनाथाय सर्वश्रेयस्कराय च भीष्माय भीष्मदायैव भीमविक्रमाणाय च मृगग्रीवाय जीवाय जिताय जितकारिणे जटिने व्यामदज्ञाय नमस्ते जातवेदसे जपाकुसुमवर्णाय जप्याय जपिताय च जरायुजाय अंडजाय श्वेदयजायोद्भिजाय च जनार्दनाय रामाय जाह्नवे जनकाय च जराजन्मादिदूराय प्रद्युम्नाय प्रमोदिने जिह्वा रौद्राय रुद्राय वीरभद्राय ते नमः चिद्रूपाय समुद्राय खद्रुद्राय प्रचेतसे इंद्रियाय इंद्रियज्ञाय नमोस्तीन्द्रानुजाय च तीन्द्रियाय साराय इंदिरापते नमः ईशानाय च ईज्ञाय ईशिताय इनाय च व्योमात्मने च व्योम्ने च नमस्ते व्योमकेशिने व्योमाधाराय च व्योमवक्त्राय सुरय व्योमवक्त्रायासुरघातिने नमस्ते व्योमदंष्ट्राय व्योमवासाय ते नमः सुकुमाराय रामाय सुभाचाराय साराय वै नमः विश्वाय विश्वरूपाय नमो विश्वात्मकाय च ज्ञानात्मकाय ज्ञानाय विश्वेशाय परात्मने एकात्मने नमस्तुभ्यं नमस्ते द्वादशात्मने
चतुर्विंशतिरूपाय पञ्चविंशतिमूर्तये षड्विंशकात्मने नित्यं सप्तविंशतिकात्मने धर्मार्थकाममोक्षाय विरक्ताय नमो नमः भावशुद्धाय सिद्धाय साध्याय सर्वाय च प्रबोधाय सुबोधाय नमो बुद्धिप्रियाय च निग्धाय च विदग्धाय मुग्धाय मुनये नमः प्रियंवदाय श्रव्याय श्रुक्श्रुवाय सीताय च गृहेशाय महेशाय ब्रह्मेशाय नमो नमः श्रीधराय सुतीर्थाय हयग्रीवाय ते नमः उग्राय उग्रवेगाय उग्रकर्मरताय च उग्रनेत्राय विग्राय सामग्रगुणशालिने बालग्रहविनाशाय पिशाचग्रहघातिने दुष्टग्रहनिघन्त्रे च निग्रहानुग्रहाय च वृषध्वजाय वृक्षाय वृषाय वृषभाय च उग्रश्रवाय शान्ताय नमः श्रुतिधराय च नमस्ते देवदेवेश नमस्ते मधुसूदन नमस्ते पुंडरीकाक्ष नमस्ते दुर्तक्षय नमस्ते करुणासिन्धो नमस्ते समितिञ्जय नमस्ते नरसिंहाय नमस्ते गरुडध्वज यज्ञनेत्र नमस्तेस्तु कालध्वज जयध्वज अग्निनेत्र नमस्तेस्तु नमस्ते ह्यमराय ह्यमरप्रिया महानेत्र नमस्तेस्तु नमस्ते भक्तवत्सला धर्मनेत्र नमस्तेस्तु नमस्ते करुणाकर पुण्यनेत्र नमस्तेस्तु नमस्ते भीष्टदायक नमो नमस्ते जय सिंहरूप नमो नमस्ते जय सिंहरूप नमो नमस्ते नरसिंहरूप नमो नमस्ते रणसिंहरूप नमो नमस्ते नरसिंहरूप उद्धृत्य गर्भितं दैत्यं निहत्याजो सुरद्विषं देवकार्यं महत्कृत्वा गद्यसे स्वात्मतेजसा अतिरौद्रनिदं रूपं दुस्सहं दुरतिक्रमं दृष्ट्वा तु चिन्तिताः सर्वा देवता स्वामुपागता एतान् पश्य महेशानं ब्रह्माणं मां शचीपतिं दिक्पालान् द्वादशादित्यान् रुद्रासुरगा रुद्रासुरगा रुद्रासुरगणां रुद्रासुर रुद्रानुर रुद्रानुरगराक्षसान् सर्वान् ऋषिगणान् सप्तमातृर्गौरीं सरस्वतीं लक्ष्मीनदीश्चतीर्थानि रतिं भूतगणान्यपि प्रसीदत्वं महासिंह उग्रभावमिमं त्यज प्रकृतिस्थो भवत्वं हि शान्तिभावं च धारय इत्युक्ता दण्डवद्भूमौ पपात संपितामहः प्रसीदत्वं प्रसीदेति पुनः पुनः मार्कण्डेय उवाच दृष्ट्वा तु देवता सर्वा कृत्वा तां ब्रह्मणो गिरं पुत्रेणापि च संवृष्टः सौम्यभावमधारयत् अब्रवीन्नारसिंहस्थो वीक्ष्य सर्वान् सुरोत्तमान् तन्त्रस्तान् भयसंविघ्नान् शरणं समुपागतान् नृसिंह उवाच भो भो देववरा सर्वे पितामहा पुरोगमा शृणुध्वं मम वाक्यं च भवन्तु विगतज्वराः जरा यद्दितं भवतां नूनं तत्करिष्यामि साम्प्रतम् एवं नाम सहस्रं मे त्रिसंज्ञं यः पठे शुचिः शृणोति वा श्रावयति पूजान्ते भक्तिसंयुतः सर्वान् कामान् वाप्नोति जीवेत् शरदां शतं यो नामभिर्नृसिंह जैरर्चयेत् क्रमशो मम सर्वतीर्थेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं सर्वपूजासु यत्प्रोक्तं तत्सर्वं लभते वृषं जातिस्मरत्वं लभते ब्रह्मज्ञानं सनातनं सर्वपापविनिर्मुक्तः तद्विष्णो परमं पदं मन्नाम कवचं बद्ध्वा विचरे जगदज्वरः भूतवेतालकूष्माण्ड पिशाच ब्रह्मराक्षसा शाकिनी डाकिनी ज्येष्ठ्या नीलीबालग्रहादिका दुष्टग्रहाश्च नश्यन्ति यक्षराक्षसपन्नगाः ये च संज्ञाग्रहाः सर्वे चाण्डालग्रहसंज्ञिका निशाचरग्रहाः सर्वे प्रणश्यन्ति च दूरतः कुक्षिरोगं च हृद्रोगं शूलापस्मारयेन्मेव च ऐकाहिकं द्वाहिकं च चातुर्दिकमधज्वरं
अधयो व्याधयः सर्वे रोगादिदेवताः शीघ्रं नश्यन्ति ते सर्वे नृसिंहस्मरणात् सुराः राजानो दासतां यान्ति शत्रवो यान्ति मित्रतां जलानि स्थलतां यान्ति वह्नयो यान्ति शीतताम् विषाण्यप्यमृता यान्ति नृसिंहस्मरणात् सुरा राज्यकामो लभेद् राज्यं धनकामो लभेद् धनं विद्याकामो लभेद् विद्यां बद्धो मुच्येत बन्धनात् व्यालव्याघ्रभयं नास्ति चोरसर्पाधिकं तदा अनुकूला भवेत् भार्या लोकैश्च प्रतिपूज्यते सुपुत्रं धनधान्यं च भवन्ति विगतज्वराः एतत्सर्वं समाप्नोति नृसिंहस्य प्रसादतः जलसन्तरणे चैव पर्वतारण्यमेव च वनेऽपि विचिरन्मत्यो दुर्गमे विषमे पथि बिलप्रवेशने चापि नारसिंहं न विस्मरेत् ब्रह्मग्नश्च पशुघ्नश्च भ्रूणः गुरुतल्पकः मुच्यते सर्वपापेभ्यः कृतघ्नः श्रीविघातकः वेदानां दूषकश्चापि माता पितृविनिन्दकः असत्यस्तु तेधा यज्ञनिन्दको लोकनिन्दकः मृत्या सकृन्नं नृसिंहन्तो मुच्यते सर्वकिल्बिषै बहुनात्र किमुक्तेन मृत्वा मां शुद्धमानसः यत्र यत्र चरेन्मर्त्यो नृसिंहस्तत्र रक्षते गच्छन्ति स्तन्वपन् भुञ्जन् जाग्रन्नपि हसन्नपि नृसिंहेति सदा स्मरन् पुमान्न लिप्यते पापै भुक्तिं मुक्तिं च विन्दते नारी सुभगतामेति सौभाग्यं च स्वरूपतां भर्तुः प्रियत्वं लभते न वैधव्यं च विन्दति न सपत्नीं च जन्मान्ते सम्यक् ज्ञानी भवेत् द्विजः भूमिप्रदक्षिणान्मत्यो यत्फलं लभते चिरात् तत्फलं लभते नारसिंहमूर्तिप्रदक्षिणात् मार्कण्डेय उवाच इत्युक्ता देवदेवेशो लक्ष्मीमालिङ्गलीलया प्रह्लादस्याभिषेकं तु ब्रह्मणेतोपदिष्टवान् श्रीशैलस्य प्रसादे तु लोकानां च हिताय वै स्वरूपं स्थापयामास प्रकृतिस्थो अभवत् तदा ब्रह्मापि दैत्यराजानं प्रह्लादमभ्यषेचयत् दैवतैः सह सुप्रीतो ह्यात्मलोकं ययौ स्वयं हिरण्यकशिपोद्भीत्य प्रपलाय सखीपतिः स्वर्गराज्यपरिभ्रष्टो युगानामेकविंशतिं नृसिंहेन हते दैत्ये स्वर्गलोकमवापतः दिक्पालाश्च सुसम्प्राप्तः स्वस्थानमनुत्तमं धर्मे मतिः समस्तानां प्रजानामभवत्तदा एवं नाम सहस्रं मे ब्रह्मणा निर्मितं पुरा पुत्रानध्यापयामास सनकादीन् महामतिः ऊतुस्ते च ततः सर्वलोकानां हितकाम्यया देवता हृदय सिद्धा यक्षविद्याधरो रगाः गन्धर्वाश्च मनुष्याश्च इहामुत्रफलैषिणः यक्षस्तोत्रस्य पाठाद्धि विशुद्धमनसो भवन् सनत्कुमारसम्प्राप्तो भारद्वाजो महामतिः तस्मात् प्राप्तो महाक्रतुः जग्राह भार्गवस्तस्मात् अग्निमित्राय सोऽब्रवीत् जैगीषव्याय सह सप्राहसोऽब्रवीच्यवनाय च तस्मामुवाच शाण्डिल्यो गर्गाय प्राह वै मुनिः क्रतुञ्जयाय सप्राह जतुकर्ण्याय संयमी विष्णुवृद्धाय सोऽप्याह सोऽपि बोधायनाय च क्रमात् विष्णवे प्राह सप्राहोद्धामकुक्षये सिंहतेजस्तस्माच्च श्रीप्रियाय ददौचनः उपदिष्टोऽस्मि तेनाहमिदं नाम सहस्रकं तत्प्रसादादमृत्युर्मे
యస్మాత్ కస్మాత్ భయం నహి మయా జగదితం నారసింహస్తోత్రమిదం తవ త్వం హి నిత్యం శుచిర్భూత్వా తమారాధయ శాశ్వతం సర్వభూతాశ్రయం దేవం నృసింహం భక్తవత్సలం పూజయిత్వా స్థవం జప్త్వా ఉత్వా నిశ్చలమానసః ప్రాప్యసే మహతీం సిద్ధిం సర్వాన్ కామాన్ వరోత్తమాన్ అయమేవ పరో ధర్మస్థితమేవ పరం తపః ఇదమేవ పరం జ్ఞానమిదమేవ మహద్వ్రతం అయమేవ సదాచార స్వయమేవ సదా మతః ఇదమేవ త్రయో వేదా సత్యాస్త్రాణ్యాగమాని చ నృసింహమంత్రాదన్యశ్చ వైదికం తు న విద్యతే యదిహాసి తదన్యత్ర ఎన్నేహాసి న తత్క్వచిత్ హరితం తే నృసింహస్య చరితం పాపనాశనం సర్వమంత్రమయం తాపత్రయోపశమనం పరం సర్వార్థసాధనం దివ్యం కిం భూయ శ్రోతుమిచ్ఛసి సర్వమంత్రమయం తాపత్రయోపశమనం పరం సర్వార్థసాధనం దివ్యం కిం భూయ శ్రోతుమిచ్ఛసి సర్వమంత్రమయం తాపత్రయోపశమనం పరం సర్వార్థసాధనం దివ్యం కిం భూయ శ్రోతుమిచ్ఛసి. ఇది శ్రీ నృసింహపురాణే నృసింహ ప్రాదుర్భావే శ్రీమద్దివ్యలక్ష్మీ నృసింహ సహస్రనామ స్తోత్రం సంపూర్ణం. ఓం శ్రీ నృసింహాయ నమః. ఓం శ్రీ లక్ష్మీ నృసింహాయ నమః. ఓం శ్రీ లక్ష్మీ నృసింహాయ నమః. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. స్వస్తి. ఈ స్తోత్రాన్ని ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్లయితే సర్వకార్య సిద్ధి కలుగుతుంది. ఆరోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది. భయం అనేది ఉండదు. శత్రు భయం అనేది ఉండదు. ఎలాంటి భయాలు ఉండకుండా సుఖంగా జీవనం సాగిపోతూ ఉంటుంది. ఆనందమయంగా ఉంటుంది. జీవితం ఆనందమయంగా ఉంటుంది. ఇది వింటూ ఉండండి. ఆరోగ్య ఐశ్వర్యాభివృద్ధి కలిగి ఆనందంగా ఉండాలని కోరుకుంటూ శుభం భూయాత్.